अथ त्रिंशः सर्गः जिते महेन्द्रेति वले रावणस्य सुतेन वै प्रजापतिम् पुरस्कृत्य ययुर्लङ्कां सुरास्तदा तत्र रावणमासाद्य पुत्रभ्रातृभिरावृतम् अब्रवीद्गगने तिष्ठन् सामपूर्वम् प्रजापतिः वत्स पुत्रस्य तव संयुगे अहोऽस्य विक्रमौदार्यम् तव तुल्योऽधिकोऽपि वा जितम् हि भवता सर्वम् त्रैलोक्यम् स्वेन तेजसा कृता प्रतिज्ञा सफला प्रीतोऽस्मि स सुतस्य ते अयम् च पुत्रोऽतिबलस्तव रावणवीर्यवान् जगतीन्द्रजिदित्येव परिख्यातो भविष्यति बलवान् दुर्जयश्चैव भविष्यत्येव राक्षस यम् राजन् स्थापितास्त्रिदशा वशे तन्मुच्यताम् महाबाहो महेन्द्रः पाकशासन चास्य मोक्षणार्थाय प्रयच्छन्तु दिवौकसः अथा ब्रवीन्महातेजा इन्द्रजित्समितिञ्जयः अमरत्वमहम् देव वृणे यद्येषमुच्यते ततो ब्रवीन्महातेजा मेघनादं प्रजापतिः नास्ति सर्वामरत्वम् हि कस्यचित्प्राणिनो भुवि पक्षिणश्चतुष्पदो वा भूतानाम् वामहौजसाम् श्रुत्वा पितामहेनोक्तमिन्द्रजित्प्रभुणाव्ययम् अथाब्रवीत्स तत्रस्थम् मेघनादो महाबलः श्रूयताम् या भवेत्सिद्धिः शतक्रतुविमोक्षणे ममेष्टम् नित्यशोहव्यैर्मन्त्रैः सम्पूज्य पावकम्

जप्यहो मे विभावसौ युध्येऽयम् देवसङ्ग्रामे तदा मे स्याद्विनाशनम् सर्वो हि तपसादेव गृणोत्यमरताम् पुमान् विक्रमेण मया त्वेतदमरत्वम् प्रवर्तितम् एवमस्त्युतितम् चाह वाक्यम् देवः पितामह मुक्तश्चेन्द्रजिता शक्रो गताश्च त्रिदिवम् सुराः एतस्मिन्नन्तरे राम दीनो भ्रष्टामरद्युतिः इन्द्रश्चिन्तापरीतात्मा ध्यानतत्परताम् गतः तम् तु दृष्ट्वा तथाभूतम् प्राहदेवः पितामहः शतक्रतो किमु पुरा करोति स्म सुदुष्कृतम् अमरेन्द्रमया बुद्ध्या प्रजाः सृष्टास्तथा प्रभो एकवर्णाः समाभाषा एकरूपाश्च सर्वशः तासाम् नास्ति विशेषो हि दर्शने लक्षणेऽपि वा ततोऽहमेकाग्रमनास्ताः प्रजाः समचिन्तयम् सोऽहम् तासाम् विशेषार्धम् स्त्रियमेकाम् विनिर्ममे यद्यत् प्रजानाम् प्रत्यङ्गम् विशिष्टम् तत्तदुद्धृतम् ततो मया रूपगुणैरहल्या स्त्री विनिर्मिता नामेह नामेहवैरूप्यम् हल्यम् तत्प्रभवम् भवेत् यस्या न विद्यते हल्यम् तेनाहल्येति विश्रुता अहल्येत्येव च मया तस्या नाम प्रकीर्तितम् निर्मितायाम् च देवेन्द्र तस्याम् नार्याम् सुरर्षभ भविष्यतीति कस्यैषा मम चिन्ता ततोऽभवत् त्वं तु शक्रतदा जानीषे मनसा प्रभो स्थानाधिकतया पत्नी ममैषेतिपुरन्दर सा मया न्यासभूता तु गौतमस्य महात्मनः न्यस्ता बहूनि वर्षाणि तेन निर्यातिता च ततस्तस्य परिज्ञाय महास्थैर्यम् महामुनेः ज्ञात्वा तपसि सिद्धिं च पत्न्यर्थं स्पर्शिता तदा स तया धर्मात्मा रमते स्म महामुनिः आसन्निराशादेवास्तु गौतमे दत्तया तया त्वं क्रुद्धस्तुह कामात्मा गत्वा तस्याश्रमं मुनेः दृष्टवांश्च तदा तां स्त्रीम् दीप्तामग्निशिखामिव सा त्वया धर्षिता शक्र कामार्तेन समन्युना दृष्टस्त्वं स तदा तेन आश्रमे परमर्षिणा ततः क्रुद्धेन तेनासि शप्तः परमतेजसा गतोऽसि येन देवेन्द्र दशाभागविपर्ययम् यस्मान्मे धर्षिता पत्नी त्वया वासवनिर्भयात् तस्मात् त्वम् समरे शक्र शत्रुहस्तम् गमिष्यसि अयम् तु भावो दुर्बुद्धे यत्स्त्वयेह प्रवर्तितः मानुषेष्वपि लोकेषु भविष्यति न संशयः तत्रार्धम् तस्य यः कर्ता त्वय्यर्धम् निपतिष्यति न च ते स्थावरम् स्थानम् भविष्यति न संशयः यश्च यश्च सुरेन्द्रस्यात् ध्रुवः स न भविष्यति एष शापो मया मुक्त इत्यसौ त्वाम् तदाब्रवीत् ताम् तु भार्यां सुनिर्भर्त्स्य सोऽब्रवीत्सु दुर्बिनीते दुर्विनीते विनिध्वंस ममाश्रमसमीपतः रूपयौवनसम्पन्ना यस्मात् त्वमनवस्थिता तस्माद्रूपवती लोके न त्वमेका भविष्यति रूपं च ते प्रजाः सर्वा गमिष्यन्ति न संशयः यत्तदेकम् समाश्रित्य बिभ्रमोऽयमुपस्थितः तदा प्रभृतिभूयिष्ठम् प्रजारूपसमन्विता सातं प्रसादयामास महर्षि गौतमम् तदा अज्ञानाद्धर्षिता विप्र त्वद्रूपेण दिवौ न कामकाराद् विप्रर्षे प्रसादं कर्तुमर्हसि अहल्यया त्वेव मुक्तः प्रत्युवाच स गौतमः उत्पत्स्यति महातेजा इक्वाकूण महारथ रामो नाम श्रुतो लोके वनम चाप्युपयासी ब्राह्मणार्थे महाबाहुर विष्णुर्माष विग्रह तम तदा भद्रे ततः पूता भविष्यसी स हि शक्तस्त्वया यद्दुष्कृतं कृतम् तस्यातिथ्यं च कृत्वा वै मत्समीपं गमिष्यसि वत्स्यसि त्वम् मया सार्धं तदा हि बरवर्णिनी एवमुक्त्वा तु विप्रर्षि राजगामस्वमाश्रमम् तपश्चचारसु महत् सा पत्नी ब्रह्मवादिनः सापोत्सर्गाद्धितस्येदम् मुनेः सर्वमुपस्थितम् तत्स्मरत्वं महाबाहो दुष्कृतं यत्त्वया कृतम् तेन त्वम् ग्रहणम् यातो नान्येन वासव शीघ्रं वै यजयज्ञम् त्वम् वैष्णवं सुसमाहितः पावितस्तेन यज्ञेन यास्यसे त्रिदिवम् ततः पुत्रश्च तव देवेन्द्र न विनष्टो महारणे नीतः सन्निहितश्चैव आर्यकेण महो एतच्छ्रुत्वा महेन्द्रस्तु यज्ञमिष्ट्वा च वैष्णवम् पुनस्त्रिदिवमाक्राम दन्वशाशच्च देवराट् एतदिन्द्रजितो नाम बलं यत्कीर्तितं मया निर्जितस्तेन देवेन्द्रः प्राणिनोऽन्येतु किं पुनः आश्चर्यमिति रामश्च लक्ष्मणश्चाब्रवीत्तदा अगस्त्यवचनं श्रुत्वा वानराराक्षसास्तदा विभीषणस्तु रामस्य पार्श्वस्थो वाक्यमब्रवीत् आश्चर्यं स्मारितोऽस्म्यद्य यत्तद्दृष्टम् पुरातनम् अगस्त्यं त्वब्रवीद रामः सत्यमेतच्छ्रुतं च मे एवं रामसमुद्भूतो रावणो लोककण्टकः सपुत्रो येन सङ्ग्रामे जितः शक्रः सुरेश्वरः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे त्रिंशः